अया ब्रह्मारोषिः गायत्री छन्दः वटुर्ब्रह्मा विष्णुवशोतः मम सिद्धये विनियोगः। ॐ श्रीलिं क्लीं कुटुकाय नमः। अतिश्यामः पद्माचन्द्रवासवं पापकर्माः पापात्मा पापसम्भव। ॐ हरि ओं नमः गणेश विघ्नस्य गिरिजानन्दनं प्रभु मम विघ्न विनाशाय गणाधिपतये नमो नमः। गुरुर्ब्रह्मं गुरुर्विष्णुः गुरुदेव महेश्वरं गुरु साक्षात् परं ब्रह्मं तस्मै श्री गुरुदेव नमोऽस्तु। ॐ हरि ओं। सर्वमङ्गलमाङ्गल्ये वरण्यवरद शुभ नारायण नमस्कृत्यं सर्वकर्माणि कारये अभिव्यक्त्यस्य सिद्ध्यर्थं पूजिते सुरासुरे सर्वविनाशाय गणाधिपतये नमो नमः। सचिपुरन्दराय नमः, मातृभ्यो नमः, ईशानाय नमः, मदनन्दाय नमः, ब्राह्मणाय नमः, सर्वेभ्यो नमः, यतुर्तन्त्रसर्वेभ्यो नमो नमः। କ୍ଷୀର କାଢ଼ିବ, କ୍ଷୀର। ॐ भूरसिः भूमिरसिः ॐ भूरसिः भूमिरसिः इतरसिः विश्वजां ईश्वरभूतनं त्वामेव उपहरिष्यं सिन्दूरिवदन्नाशवातर्मय हृदयं गुप्तधारः और्मिकाष्ठः हिन्दुर्गुणवानः। ॐ हरिः गुरुदेवं त्रिपुरा रामः सदुर्गः गङ्गाद्य सूर्यासुराष्ट्रः जयमानस्य द्विकारकः गङ्गैवं गोदावरी नर्मदिन्दु कावेरी सन्निधि गुरु गुरुकः ब्रह्मसमुस्राणि च एतत् नमः कण्डं कण्डं पुरोहन्ति नमो नमः। ॐ हरिः ॐ। कलशस्य मुखिरुद्र कण्ठे विष्णोर्प्रकृतिता अधश्चैव ब्रह्मा मध्यमात्रो गणासुता सागर सदसुदीपानि उदधाने श्रीयुता मोजयतः। ॐ हरिः ॐ। ସମସ୍ତେ ଗଣେଶଙ୍କୁ ଧ୍ୟାନ କର୍ମା। କଳସରେ ଗଣେଶଙ୍କୁ ଧ୍ୟାନ। ଏଇଟା ମୁଠା ଦେଇଦେ। खर्वस्तुलां तनुगजेन्द्रवदनं लम्बोदरं सुन्दरं प्रसदनमदगन्धलुब्धं व्याळगण्डस्थुलं दन्ताघाते विदरितारि रुधिरे सिन्दूर शुभाङ्करं वन्दे शैलसुधासुतं गणपति सिद्धिप्रदा कामदाम्। ॐ गं गणानन्दं गणपतिगुं हवामहे प्रियानन्दं प्रियपतिगुं हवामहे निधिनन्दं निधिपतिगुं हवामहे वसु मम आहमजानि गौतम्मा त्वमजासि गौतम्माः। ॐ गं गणपते नमः। गं गणपते मावयामि। गं गणपतेभ्यो एष मण्डलेः अत्रागच्छतः। ॐ वरुषस्तम्भनस्य वरुषस्तम्भसज्जनिस्थः वरुषस्तम्भसदन्यासे वरुषसदमासे। ॐ बं वरुणाय नमः। बं वरुणाय मावयामि। बं वरुणाय एष मण्डलत्रागच्छतः। ॐ आक्रूशरस वर्तमान निवेशजनं नमृतमृत्यं च हिरण्याय देवज्योतिः भुववानि पश्यनः आदितरि नवग्रहेभ्यो नमः नवग्रहेभ्यो आमयामि नवग्रहेभ्यो समत्रत्रागतः ॐ त्रातरवेन्द्रमिन्द्र।